गुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति बहुलुण्ठन कोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्द। जयतु देवो देवकी नन्दनोऽयं जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु मेघश्यामलः कोमलाङ्गो जयतु पृथ्वी भारनाशो मुकुन्दः। मुकुन्दमूर्नापनिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयोर्द्वन्द्वमुद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुं रम्या रामां मृदुतनुलता नन्दने नापिरन्तुं भावे हृदयभवने भावयेयं भवन्तं नास्ता धर्मेण वसु निजयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत् प्रत्यं मम भवतुं जन्म जन्मान्तरेऽपि तत्पादाम्बोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम् अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्णत्वदीयपदपङ्कजपञ्जरान्तं मध्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदारिमुनिवृन्दवन्दितं करचरणसरोजे कान्तिमन्नेत्रमीने शममुषिभुजवीचिव्याकुले गाढमार्गे हरिसरसिविगाः तेजोजलोकं भवमरुपरिखिन्नः खेदमद्य त्यजामि सरसिजनयने शशङ्खचक्रे बुरदिवा विरमस्वचित्तरन्तुं सुखतरमपरं न चातु जाने हरिचरणस्मरणामृतेन तुल्यं माभिर्मन्दमनो विचिन्त्य बहुधा यामे शिरं यातनाः नामीनः प्रभवन्ति पापरिपः स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणं लोकस्य विसनापनो धनकरो दासस्य किं न क्षमः भूजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितकलत्रत्राणबालातिथानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपूतो नराणाम् भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मगाः कातरत्वं सरसिजदृशिदेवे दावकी भक्तिरेका नरकविधिनिषन्ना तारयिष्यत्यवश्यं तृष्णातो ये मननपवनोद्धूतमोहोर्मिमाले दारावर्ते तनयसहजग्राहसङ्कर्कुले च संसाराख्ये महति जलदौ मज्जतां न स्त्रीरामन् पादाम्बोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं श्रीनपुण्याशनमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्या न जातं मा स्मार्षं माधव त्वामपि वो न पते चेतसा पुह्नुवानाम् मा भुवं त्वच्छफर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणिद्वन्द्वसमर्चयाच्युतकथा श्रोतद्वयत्वं शृणु कृष्णं लोकयलोचनद्वयारेर्गच्छामि जिग्रग्राणमुकुन्दपादतुलसीमूर्धन्यमादोक्षिजं हे लोकाशिन्तपसूतिमननव्याधे चिकित्सामि मां योगज्ञाः समुदाहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकमूतं कृष्णाख्यमापीयतां तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकं हे मर्त्याः परमं हितं शृण्वो वक्ष्यामि संक्षेपतः संसारार्णवमापदुर्मि बहुरं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम्
मंत्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरनुः पयांसि कनिकाः फल्गुः स्फुलिङ्गो लघुः तेजोनिःश्वसनं मलोत्तरुतरं रन्ध्रं सुसूक्ष्मं नभः शुद्रा रुद्रपितामहः प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्रस्तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सर्वमोद्गमैः खण्डेन सर्गद्गदेन नयनेन जीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दविरज्ञानामृतास्वादिनाम् अस्माकं सरसीरुहाक्षततं सम्पद्यतां जीवितं हे गोपालक हे कृपाजलन्दे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधवा हे रामानुज हे जगत्रे गुरु हे पुण्डरीकाक्ष मां हे गोपीजननाथ पालय परं जानामि न त्वां विना भक्तापाय भुजङ्गगारुदमनिः त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमनिः सौन्दर्यमुद्रामणिः ह्यः कान्तामणि रुक्मिणी गणकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिः दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रं कल्पनिषद्वाक्यसम्पूज्यमन्त्रं संसारोत्तारमन्त्रं समुपचिततमः सङ्गनित्यानमन्त्रं सर्वेश्वर्यैकमन्त्रं विषणभुजगसन्त्रस्तसन्त्राणमन्त्रं जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्मसाफल्यमन्त्रं व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधं दैत्येन्द्रातिकरौषधं त्रिभुवनी सञ्जीवनैकौषधं भक्तात्यन्तैतौषधं भवभयप्रध्वंसनैकौषधं श्रीयप्राप्तिकरौषधं पिबमनः श्रीकृष्णदिव्यौषधम् आम्नायाभिसनान्यरण्यरुदितं वेदव्रतानिन्वहं वेदश्चेदफलानि पूर्तविदयः सर्वे हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पदद्वन्द्वाम्बोरुह संस्कृतिर्विजयते देवः स नारायणः श्रीमन्नामपोच्यनारायणाख्यं केन प्राप्तोर्वाञ्छितं पापिनोऽपि हानः पूर्वं वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव तद्भृत्यभित्यभिच्चालकभित्यभित्यभित्यस्य भित्येति मां स्मरलोकनाथा नातेन पुरुषोत्तमेत जगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषादमं कतिपय ग्रामेशमन्पातरम् सेवायै मृगयामहे नमो मुखावराकावयं मदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्ददाम्नि हरणेन कृशानुना कृशोऽसि स्मरसि न चक्रपदाक्रमं मुरारेः तत्त्वं ब्रुवाणानि परं प्रसन्मान् मधुश्चरन्ति वसतां फलानि प्रावर्तय प्राञ्जलिरस्मिज्जिह्वे नामानि नारायणगोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं श्लथसन्धिर्जर्जरं किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब दारावारकरवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकरं तावकी देवकी ते माता मित्रं बलरिपुस्तुतस्त्वय्यतोऽनन्यजाने कृष्णो रक्षतु नो जगत्रे गुरुः कृष्णं नमस्याम्यहं कृष्णे नामरशत्रवो विनियताय कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहं कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व मां तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागरनिमग्नमन्तदीनं उद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलं स्मरामि नारायण तत्त्वमव्ययं श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीराम पद्माक्ष हरे मुरारे
अनन्तवैकुण्ठं कुण्ड कृष्ण गोविन्द दामोदर माधवेति वक्तुं समर्थोऽपि न वक्ति कश्चिदहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययं हृत्पद्ममध्ये सततं व्यवस्थितं समाहितानां सतताभयप्रदं ते यान्ति सिद्धिं परमंशवैष्णवीं क्षीरसागरतरङ्गशिखरात् सारतारकितचारुमूर्तये भोगिभोगशयनीयशायिने माधवाय मधुविद्विषे नमः यस्य प्रियो क्षितिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्माक्षरावभूतां तेनाम्बुजाक्षशरणामृतषट्पदेन याज्ञाकृतं कुलकृतिर्यं कुलशेखरेण इति कुलशेखरप्रणीतं मुकुन्दमाला।